सोदकङ्कलशभाधाय ब्राह्मणैः सह कपलां स्मारयतु शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु गृहे धनधान्य समृद्धिरस्तु सर्वसम्पदस्तु प्रजापतिस्त्रियां यशः पुष्कयोरदधात्समौ कामस्य तृप्तिमानन्दौ तस्याग्ने भाजयेहमा मोदः प्रमोद आनन्दः पुष्कयोर्निहितः सपः श्रुत्वेव कामस्य तृप्त्यानि दक्षिणानां प्रतिगृहे मनसश्चित्तमागोधियो वाचः सत्यमसीमहि वसूनाघोरोपमन्नस्य मयि श्री मयि श्री श्रयतां मयि यदाहमस्याद्रुमको स्त्रियै भवानो यदास्यै तृप्यति कृतं सुप्रिये प्रिया एवं भगस्य तृप्त्यानि यज्ञस्य काम्यः प्रियः तदा वीक्ष्यन्निर्वदति तदेति वायुराः ततु अन्देति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणां इतरो अनन्ति प्रजा मे कामा